अस्तु, प्रार्थनां करोतु कृपया। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावतीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। हरि ओम्। नमः सर्वेभ्यः पुनरेकवारं। कथं सन्ति सर्वे? कुशलिनः महोदय। कुशलं महोदय। उत्तमम् उत्तमम्। तर्हि अत्र कारकम् इत्यस्य पठनम् अग्रे सारयाम। कारकम् इति पुस्तकम् इण्टर्नेट् मध्ये अपि अस्ति, तदेव दृष्ट्वा अग्रे सरेम। आम्, मम स्क्रीन् दृश्यते वा? अस्तु। तर्हि अत्र वयम् एतावत्पर्यन्तं कर्ता कर्म करणस्य अपि पठनं कृतवन्तः। सम्प्रदानं खण्डिकोपाध्यायः शिष्याय चपेटां ददाति तदपि अभवत्। तस्मात् परम् अपादानस्य अपि प्रायः पठनम् आरम्भीकृतवन्तः इति मम स्मरणम्। आम् महोदय, आरम्भं कृतवन्तः। सप्तमे पुटे वयम् अत्र स्थगयितवन्तः। खलु? उत्तमम्। महोदय तत्र फुल् स्क्रीन् कर्तुं शक्नोति। एकनिमिषं करोमि महोदय, एकनिमिषम्। तर्हि के आगतवन्तः अत्र? विद्या महोदय, शैलजा वि, शैलजा पेम्मराजु महोदय अपि अस्ति वा? आम्, उत्तमम्। किन्तु सा केवलं श्रोतुम् इच्छति अद्य। अस्तु अस्तु अस्तु। युबि महोदय दृष्टवान् अहं तं। गुरु महोदय नास्ति वा? अस्ति, उत्तमं। जेके महोदय अपि अस्ति। स्मिता महोदय नास्ति। नास्ति वा? तर्हि अन्यः कोऽपि सुनीता भगिनी न आगच्छति। नागच्छति। तर्हि अस्तु महोदय, एकः सामान्य प्रश्न पृच्छामि वा? पृच्छतु महोदय, अवश्यं। कारकम् अस्य महत्त्वं किम् अस्ति? महत्त्वम् इति वा? आम्, जेनेरिक् कारकविषये बिग् पिक्चर्। आमामां। तर्हि भाषायां वाक्यानि सन्ति, वाक्येषु पदानि सन्ति, पदे अक्षराणि सन्ति, सत्यं? तर्हि पदनिर्माणावसरे यदा अक्षराणां सामीप्यं भवति तत्र सन्धिकार्यं भवति। तथैव पदनिर्माणावसरे समासस्य अपि विषयः। यदि पदद्वयं मिलित्वा एकस्य एव पदस्य निर्माणं भवति तर्हि समासः। तदनन्तरं पदानां समूहः वाक्यम्। तर्हि वाक्ये कस्य पदस्य किं कार्यम् इति अवगमनार्थं कारकम्। कस्य पदस्य वाक्ये किं प्रयोजनम् इति अवगमनार्थं कारकविषयः। तदनन्तरं कारकं गृहीत्य तस्य पदस्य का विभक्तिः इति अग्रिमः विषयः। यदि कारकम् अज्ञात्वा अपि, यथा एतावत्पर्यन्तम् अस्माभिः विभक्तीनां पठनं कृतमस्ति, तावदेव समीचीनं भवति खलु। तस्मादुपरि किमर्थं कारकं पठामः इति विषयः आगन्तुं शक्नोति। एतदेव मम प्रश्नः अस्ति। सत्यं सत्यं। तर्हि तत्र किं भवति, यदि कुत्रचित् भ्रमः भवति, उदाहरणार्थं यदा अहं प्रायः गतकक्षायामपि उदाहरणं दृष्टवान्। बालकः माता बालकाय भोजनं खादयति।
तत्र बालकाय भवति वा बालकं भवति इति प्रश्नः उदेति खलु। माता भोजनं खादयति, बालकं खादयति वा बालकाय खादयति इति प्रश्नः अस्ति चेत् कथं वा जानीमः? उदाहरणार्थं तत्र तथैव अन्ये बहवः अपि प्रश्नाः भवितुम् अर्हन्ति। तेषां यदि शास्त्रोक्तरीत्या समीचीनम् अवगमनम् एकवारं भवति चेत् कुत्रचित् अपि कोऽपि सन्देहः जायते चेत् वयं कारकं चिन्तयित्वा निश्चयेन वक्तुं शक्नुमः। सः एव विषयः। तस्मादेव कारकस्य पठनम् अनन्तरं भवति। अस्माकं स्तरे कारकम् इति उचितम्। तर्हि स्पष्टं वा अस्तु। सामान्यतः? आम्। अस्तु। तर्हि अग्रे उदाहरणानि आगच्छति। कर्मकारकविषये एव बहूनि उदाहरणानि आगच्छति। तत्र अस्य प्रश्नस्य समाधानं समीचीनतया प्राप्स्यते, द्रक्ष्यामः। अपादानस्य विषये कः पठति? विद्यामहोदया पठति वा? आरम्भे करोतु। अपादानं ध्रुवमपाये पादानम् अपायः विश्लेषः ध्रुवम् अवधिभूतं विश्लेषे साध्ये अवधिभूतं कारकम् अपादानं स्यात् इति सूत्रार्थः। विभागाश्रयः अपादानं भवति इति फलितार्थः। यथा पर्णं वृक्षात् पतति, पद् धातोः अर्थः अधोदेशसंयोगरूपं फलं, तदनुकूलक्रिया च। पतनक्रियाश्रयः पर्णं कर्तृ, अवधिभूतः विभागाश्रयः वृक्षः, अतः वृक्षः अपादानं। यत्र अपादानस्य प्रसक्तिः तत्र द्वयोः संयुक्तयोः विभागः भवेत् एव। यथा अत्र संयुक्तयोः वृक्षपर्णयोः विभागः जातः अस्ति। उत्तमम्। तर्हि अत्र विभागः कयोः जातः अस्ति अस्मिन् उदाहरणे? पर्ण न, विभागः तु द्वयोः। विभागः द्वयोः खलु। तत्र पर्णम् अस्ति, वृक्षः अस्ति। वृक्षः पर्णं पतति, तस्मिन् अस्यां क्रियायां विभागः जातः। कयोः विभागः जातः इत्युक्ते वृक्षपर्णयोः विभागः जातः। अस्मिन् अवसरे कस्य अपादानकारकं संज्ञा इति प्रश्नः। विभक्तिविषयः तु अनन्तरम् आगच्छति। अपादानकारकसंज्ञा कस्य इति प्रथमः प्रश्नः। तदनन्तरम् अपादानकारकं गृहीत्वा तस्य पदस्य का विभक्तिः इति प्रश्नः उदेति। तर्हि अत्र किं दत्तमस्ति? अग्रिमे अस्य प्रश्नस्य समाधानम् अग्रिमे परिच्छेदे अस्ति। महोदय, अवधिभूतः इत्युक्ते अत्र उपरितनभागे दत्तमस्ति खलु। ध्रुवम् अवधिभूतम् इत्युक्ते विभागाश्रयः। अवधिभूतः विभागाश्रयः इति तस्य। महोदय, भवतः मुखं न दृश्यते। कथं वा न दृश्यते? दृश्यते महोदय। No, we can see. तर्हि अत्र पुटं दृश्यते वा न वा? पुटं दृश्यते। पुटस्य दर्शनमेव अत्र आवश्यकम्। अस्तु, तत्र अवधिभूतम् इत्युक्ते विभागाश्रयः इत्येव चिन्तयतु। अत्र अवधिभूतं विभागाश्रयः। कथं वा अवधिभूतम् इति उक्तम् इति उत्तमः प्रश्नः। तस्य अवधि इत्यस्य भूतः इत्यस्य किं वा कः वा अर्थः इति यदि प्रश्नः अस्ति चेत् आम्, सत्यं, तावदेव अर्थः। विभागस्य आश्रयः कः इति। अस्तु, तर्हि तस्य तान्त्रिकी संज्ञा काचित् अस्ति वा न वा इति उत्तमः प्रश्नः। द्रक्ष्यामः।
किन्तु सूत्रे तु साक्षात् केवलं ध्रुवम् इति दत्तमस्ति। अपायः इत्युक्ते विश्लेषः, विश्लेषः इत्युक्ते विभागः, ध्रुवम् इत्यस्य सामान्यार्थः अवधिभूतम् इति दत्तमस्ति। अस्माकं सः एव प्रश्नः, अवधिभूतम् इत्यस्य कः अर्थः, तर्हि विभागाश्रयः इति अर्थं चिन्तयित्वा अग्रे सरेम। सरेम महोदय? अस्तु महोदय। तर्हि अग्रिमः शैलजा महोदय पठतु। शैलजा वि। विभागः वृक्षे पर्णे च अस्ति। विभागस्य द्विनिष्ठत्वात् अतः पर्णमपि विभागाश्रयः एव इत्यतः पर्णमपि कुतः अपादानं न भवति इति शङ्का जायते। तत्र इदं समाधानं। पर्णं यथा विभागाश्रयः तथा क्रियाश्रयः अपि। अतः विभागाश्रयत्वात् पर्णम् अपादानसंज्ञकं पतनक्रियाश्रयत्वात् कर्तृसंज्ञकम् अपि। एकस्य एव द्वयोः प्रसक्तौ परसंज्ञा एव कर्तव्या। अष्टाध्याय्याम् अपादानसंज्ञायाः अपेक्षया कर्तृसंज्ञा एव परा। अतः पर्णस्य कर्तृसंज्ञा एव न तु अपादानसंज्ञा। अत्र प्रमाणं विप्रतिषेधे परं कार्यम् इति सूत्रम्। यथा वा तावदेव। तर्हि एतस्य अर्थः कः? विप्रतिषेधे परं कार्यम् इति परिभाषासूत्रम्। तेन सूत्रेण किं विहितम् अस्ति इत्युक्ते एकस्मिन् प्रसङ्गे एव यदि द्वयोः सूत्रयोः प्रसक्तिः भवति चेत् तस्मिन् अवसरे यत् सूत्रं परमस्ति तस्य कार्यम् इत्येव। तर्हि अत्र कः प्रसङ्गः? अत्र अपादानसंज्ञा द्वयोः अपि भवितुम् अर्हति, वृक्षस्य पर्णस्य च। किन्तु अत्र अस्मिन् वाक्ये पतनक्रियायाः आश्रयः कः? पर्णम् एव पतति खलु। तर्हि पतनक्रियायाः आश्रयः पर्णम्। तस्मात् कारणात् कर्तृकारकसंज्ञा अपि पर्णस्य एव। तर्हि पर्णस्य द्विधा संज्ञा भवति अत्र। एकं तु अपादानसंज्ञा, द्वितीया किं भवति? कर्तृकारकसंज्ञा। तर्हि अस्मिन् अवसरे एकस्य एकमेव संज्ञा भवतु इत्यपि नियमः अस्ति। अत्र उक्तं नास्ति सः कः नियमः। तर्हि अत्र परं सूत्रं किमस्ति? कर्तृसंज्ञाविधायकसूत्रं परमस्ति 54 तस्मात् कारणात् पर्णस्य कर्तृसंज्ञा न तु अपादानसंज्ञा इति समाधानं। स्पष्टं वा एतद्? आम्। अस्तु। तर्हि अग्रे किं भवति? यथा वा। अत्र उदाहरणानि सन्ति। युबि महोदय पठतु उदाहरणम्। कृष्णः गोकुलात् आगच्छति। आगमन क्रिया आश्रयः कृष्णः कर्ता। संयुक्तयोः कृष्णगोकुलयोः कृष्णस्य आगमनेन विभागः जातः। तदा अवधिभूतः विभागाश्रयः गोकुलम्। अतः गोकुलम् अपादानम्। तर्हि अत्र का क्रिया भवति? अत्र आगच्छन् आगमनक्रिया। आगमनक्रिया। तस्याः क्रियायाः आश्रयः कृष्णः। तर्हि कृष्णः कर्ता। तर्हि अत्र गोकुलम् अथवा गोकुलः, प्रायः गोकुलम् एव, गोकुलं, कृष्णः गोकुलं, द्वयोः विभागः जातः। अस्मिन् अवसरे अवधिभूतः विभागाश्रयः गोकुलम्। तेन किं? गोकुलम् इत्यस्य अपादानसंज्ञा। गोकुलम् अपादानम्। स्पष्टम्? अग्रे पठतु महोदय एव। महोदय, ध्रुवम् इत्युक्ते तत्र किञ्चित् कालात् अनन्तरं
वृक्षः अपि न गच्छति किमपि दूरे न गच्छति, किन्तु अश्वः तादृशः अस्ति चेत् सः अपि ध्रुवं नास्ति, सः अपि गन्तुं शक्नोति किल। सत्यं सत्यं तस्य उदाहरणं वयं दृष्टवन्तः गतकक्षायामपि। तर्हि रिलेटिव्लि कः अवधिभूतः इत्येव। तथा सर्वं किमपि ध्रुवं नास्ति यदि वयं चिन्तयामः चेत्। आम्। पृथ्वी अपि सञ्चरति एव खलु। अस्तु, अग्रिमम् उदाहरणं पठतु महोदय। पान्तः अन्तः पर्वतात् अवरोहति। अवरोहण क्रिया आश्रय पान्तः कर्ता। संयुक्तयोः पान्थ पर्वतयोः अवरोहणेन विभागः जातः। तदा अवधिभूतः विभागाश्रयः पर्वतः, अतः पर्वतः अपादानम्। तर्हि अत्रापि अपादानक्रिया एव, किन्तु अत्र अपादानं कया क्रियया भवति? अवरोहणक्रियया अपादानम्। अत्र पूर्वस्मिन् उदाहरणे अपादानम् आगमनक्रियया अभवत्, अस्मिन् उदाहरणे अपादानम् अवरोहणक्रियया अभवत्। अवरोहण इत्युक्ते किम्? क्लैम्ब डाउन्। सत्यं। तर्हि पान्तः इत्युक्ते पथिकः। कश्चन पथिकः पान्थः, सः किं करोति? अवरोहति। तर्हि तेन अवरोहणेन विभागः जातः। पूर्वं किम् आसीत्? पान्तः पर्वतस्य उपरि आसीत् कुत्रचित्, तयोः मेलनं, तस्मात् अवरोहणक्रियया विभागः जातः। अस्मिन् अवसरे विभागाश्रयः अवधिभूतः विभागाश्रयः पर्वतः, तस्मात् पर्वतः अपादानम्। तर्हि अपादानं कया क्रियया भवितुम् अर्हति इति पृच्छामः चेत् न तु केवलम् आगमनक्रियया, अवरोहणक्रियया अपि तथैव परस्मिन् उदाहरणे डयनक्रियया अपि कथम् अपादानं भवति इति दत्तमस्ति। पठतु युबि महोदय एव। खगः वृक्षात् डयते। डयनक्रिया आश्रयः खगः कर्ता। संयुक्तयोः खगवृक्षयोः डयनेन विभागः जातः। तदा अवधिभूतः विभागाश्रयः वृक्षः, अतः वृक्षः अपादानम्। तावदेव स्पष्टं। तर्हि अत्र डयनक्रिया इति क्रिया भवति, तस्मात् विभागः। तर्हि सूत्रं किम् आसीत्? ध्रुवमपाये पादानम्, ध्रुवमपाये पादानम् इति सूत्रम्। अपादान कारक संज्ञा विधायक सूत्रम् एतत्। अस्तु, कर्तृसंज्ञासूत्रं किम् अस्ति? 54 किम् अस्ति? कर्तृसंज्ञक स्वतन्त्रः कर्ता। स्वतन्त्र। स्वतन्त्रः कर्ता, आम्, तदेव। अत्र दत्तमस्ति वा? न अत्र नास्ति। आम्, 1454 स्वतन्त्रः कर्ता इत्येव। Page 4, yes. सरेम अग्रे। अधिकरणम् इति अन्तिमं कारकम्। षट् कारकाणि खलु। तर्हि अन्तिमं कारकम् अधिकरणम्। अग्रे पठतु, गुरुमहोदय पठतु। आधारोऽधिकरणम् कर्तृकर्मद्वारा तन्निष्ठक्रियायाः आधारः कारकम् अधिकरणसंज्ञः स्यादिति सूत्रार्थः। कर्तरि विद्यमानक्रियायाः कर्मणि विद्यमानफलस्य वा आधारः अधिकरणसंज्ञको भवतीति फलितार्थः। किं जातम् अत्र? कर्तृकर्मद्वारा तन्निष्ठक्रियायाः आधारः। तन्निष्ठक्रियायाः इत्युक्ते कर्तृद्वारा अथवा कर्मद्वारा क्रियायाः आधारः कारकं, यत्किमपि कारकम् आधारः भवति
तत्कारकम् अधिकरणसंज्ञः स्यात् इति सूत्रार्थः। इत्युक्ते सामान्यार्थः कः? अधिकरणकारकसंज्ञा कस्य भवति इति प्रश्ने सति क्रियायाः आधारः यत् अस्ति तस्य अधिकरणसंज्ञा। तर्हि अत्र कर्ता कस्य आधारः अस्ति इति चिन्तयतु। अत्र प्रश्नः भवितुम् अर्हति, कर्ता अपि क्रियायाः आधारः एव खलु इति। आम् आम् किमर्थम् अधिकरणम् इति भिन्नमिति प्रश्नः भवितुम् अर्हति। तस्य समाधानम् अत्रैव अस्ति, अधोभागे द्रक्ष्यामः। अनन्तरं किम् उक्तमस्ति अत्र? कर्तरि विद्यमानक्रियायाः कर्मणि विद्यमानफलस्य वा आधारः अधिकरणसंज्ञकः भवति इति फलितार्थः। तर्हि अत्र आधारः कस्य कस्य भवितुम् अर्हति इति तत्र द्विधा भेदाः भवितुम् अर्हति। अत्रैव द्वे अपि अत्र उक्ते स्तः, द्रक्ष्यामः। प्रथमम् अस्ति कर्तृनिष्ठक्रियायाः उदाहरणं, द्वितीयमस्ति कर्मनिष्ठक्रियायाः उदाहरणम्। एकैकं द्रक्ष्यामः। गुरुमहोदय पठतु अग्रे। निष्ठ इत्युक्ते तन्निष्ठक्रियायाः, अत्र निष्ठ इत्युक्ते किम् इति वा द्रक्ष्यामः। अत्र उदाहरणं दृष्ट्वा तस्य निरूपणं कुर्मः। आम्। कर्तृनिष्ठक्रियायाः उदाहरणं। बालः कटे उपविशति। उपसर्गपूर्वकविषधातोः अर्थः यत्किञ्चित् देशसंयोगरूपं फलं तदनुकूलक्रिया च। उपवेशनक्रियायाः आश्रयः बालः कर्ता। बाले विद्यमानायाः क्रियायाः आधारः कटः, अतः कटः अधिकरणम्। कर्मनिष्ठक्रियायाः उदाहरणम्। एतत् स्पष्टं वा? कर्तृनिष्ठक्रियायाः उदाहरणं महोदय उपसर्गपूर्वकविषधातुः उपविश् इति। उपविश् इति धातुः यदि द्रक्ष्यामः, विश् इति धातुः, उप इति उपसर्गः। तर्हि उपसर्गपूर्वक विश् धातोः अर्थः किम् अस्ति? यत्किञ्चित् देशसंयोगरूपं फलं तदनुकूलक्रिया इति अर्थद्वयम्। प्रत्येकस्य धातोः अर्थद्वयम् इति अस्माभिः पूर्वमेव दृष्टमस्ति। एकः अर्थः तु फलं धातोः, फलानुकूलक्रिया इति द्वितीयार्थः। व्यापारः, सत्यं, व्यापारः, तदनुकूलव्यापारः इति द्वितीयार्थः। तर्हि अत्र उपवेशनक्रियायाः उपवेशनव्यापारस्य आश्रयः बालः कर्ता। बाले विद्यमानायाः क्रियायाः आधारः कटः। तर्हि बाले विद्यमानायाः क्रियायाः आधारः, तर्हि क्रिया कुत्र भवति? बाले एव भवति। आम्, बाले एव क्रिया अस्ति। तस्याः क्रियायाः आधारः कटः। तत्र सूक्ष्मभेदः अस्ति। तर्हि पुनरेकवारं द्रक्ष्यामः अग्रिमस्य उदाहरणानन्तरं। पठतु अग्रे महोदय। कर्ता तस्य आधारः न क्रिया आधारः। अत्र क्रियायाः आश्रयः बालः, आम्, आधारः कटः। आश्रयः आधारयोः अत्र सूक्ष्मभेदः अस्ति। अत्र यदि मम प्रश्नः कस्य आधारः? बालस्य आधारः कटः वा क्रिया तस्य आधारः? उत्तमः प्रश्नः। अस्मिन् उदाहरणे न तु बालस्य किन्तु क्रियायाः आधारः कटः। कर्मस्य अग्रिमे अस्ति, कर्मणः उदाहरणं अग्रिमम् उदाहरणम् अस्ति। तत् उदाहरणं दृष्ट्वा पुनरेकवारम् अवलोकनं कुर्मः। पठतु अग्रिमम् उदाहरणं महोदय। कर्मनिष्ठक्रियायाः उदाहरणम्।
सूदः ओदनं स्थाल्यां पचति। पच धातोः अर्थः विक्लित्तिरूपफलं तदनुकूलक्रिया च। पाकक्रियाश्रयः सूदः कर्ता। विक्लित्तिरूपफलाश्रयः ओदनः कर्म। कर्मभूते ओदने वर्तमानस्य विक्लित्तिरूपफलस्य आधारः स्थाली। अतः स्थाली अधिकरणम्। बालः कटे उपविशति इति उदाहरणे उपवेशनक्रिया बाले अस्ति, अतः साक्षात् क्रियायाः आधारः बालः एव। बालद्वारा क्रियायाः आधारः कटः। सूदः ओदनं स्थाल्यां पचति इति उदाहरणे विक्लित्तिरूपफलम् ओदने अस्ति, अतः साक्षात् फलस्य आधारः ओदनम् एव। ओदनद्वारा फलस्य आधारः स्थाली, अतः सर्वत्र परम्परया क्रियायाः फलस्य वा आधारः एव अधिकरण भवति इति ज्ञेयम्। कर्तुः कर्मणः वा आधारः अधिकरणं भवति इति बालान् उद्दिश्य बोधनं वरम्। अत्र बालान् उद्दिश्य बोधनं वरम् इत्युक्ते अस्माकं कृते आरम्भिकस्तरे महाबलेश्वरभट्टः अत्र वदति कस्य आधारः अधिकरणं भवति। तर्हि आरम्भिकस्तरे एतावत् वचनं समीचीनं। कर्तुः आधारः अधिकरणं, नो चेत् कर्मणः आधारः। किन्तु सूक्ष्मदृष्ट्या द्रक्ष्यामः चेत् पश्यामः चेत् परम्परया क्रियायाः फलस्य वा आधारः एव अधिकरण भवति। तर्हि परम्परया इत्युक्ते किम्? अत्र पुनरेकवारम् अत्र द्रक्ष्यामः। बालः कटे उपविशति इति उदाहरणे उपवेशनक्रिया कुत्र भवति? बाले अस्ति। उपवेशनक्रिया इत्युक्ते किं? कथम् उपविशति बालकः? तत्र किञ्चित् कर्तव्यं खलु। तर्हि उपवेशनक्रियायाः अवसरे हस्ताभ्याम् आसन्दं गृहीत्वा तदनन्तरं अधः स्थापनीयं शरीरं। तत्र या कापि क्रिया भवति सा सर्वा क्रिया कुत्र भवति? बाले अस्ति। उपवेशनक्रिया बाले अस्ति। यदि उपवेशनक्रियायाः वर्णनं करोतु इति अहं वदामि चेत्, यदि भवन्तः सर्वे 5-6 वाक्यानि लिखन्ति चेत् तस्मिन् वर्णने केवलं बालकस्य एव वर्णनमस्ति खलु। उपवेशनक्रिया कथं भवति इति कथं वा लेखितुम् अर्हामः? किं किं करोति बालकः उपवेशननिमित्ते किं किं करोति इत्युक्ते सर्वं किमपि वक्तुं शक्नुमः। आरम्भे तत्र आसन्दः अस्ति, तत्र आसन्दं प्रति बालकः गच्छति, तदनन्तरं हैण्डल्स् इति किमपि अस्ति, तं गृहीत्वा सः तस्य शरीरम् अधोभागे नयति, नीत्वा तत्र स्थापयति इति किञ्चित् वक्तुं शक्नुमः। कटे उपविशति इति यत् अस्ति, तत्र आसन्दः इति मा चिन्तयतु। कटः अस्ति, सः कटस्य उपरि गच्छति, तत्र तदनन्तरं तस्य पादस्य भिन्ना रचना कृत्वा सः अधोभागे स्वस्य शरीरं स्थापयति इति वर्णनं वक्तुं शक्नुमः। एतत् सर्वं वर्णनं एषा सर्वा क्रिया कुत्र भवति? बाले एव भवति। तर्हि साक्षात् क्रियायाः आधारः कः? बालः एव। तदनन्तरं बालद्वारा या क्रिया कृता अस्ति तस्याः क्रियायाः आधारः कटः। एषा सर्वा क्रिया कुत्र भवति? भूमौ भवति वा कटे भवति वा आसन्दस्य उपरि भवति इति पृच्छामः चेत् कुत्र भवति? कारयाने भवति। बालस्य उपवेशननिमित्तं या क्रिया कृता बालेन सा क्रिया कुत्र भवति इति प्रश्ने सति कटः इति उत्तरं प्राप्तुं शक्नुमः। स्पष्टं? वाक्यं तु एकमस्ति, बालः कटे उपविशति। केवलम् उपविशति इति चिन्तयित्वा उपवेशनक्रिया कुत्र भवति इति प्रश्नस्य समाधानं कुत्र प्राप्स्यते? बाले।
तदनन्तरं यदि वयं चिन्तयामः बालेन या क्रिया कृता उपवेशननिमित्तं सा सर्वा क्रिया कुत्र अभवत् तस्याः क्रियायाः आधारः कः इति प्रश्ने कटः इति उत्तरं प्राप्तुं शक्नुमः। स्पष्टं? सेकेंड डिग्री कनेक्शन अस्ति तत्र क्रियायाः हा क्रिया अनुसार तत्र अधिकरणस्य आवश्यकता अस्ति वा नास्ति तत्र अधिकरणं भवति खलु। सत्यं सत्यं बालकः पत्रं लिखति तत्र अधिकरणं तत्र क्रियायाः आधारः किमपि नास्ति अस्मिन् तत् सर्वाणि उदाहरणे। कारकाणि उत्तमं सर्वाणि कारकाणि विवक्षानुगुणमेव इति प्रथमः प्रश्नः। प्रायः गतकक्षायामपि शैलजापि माराजु महोदया पृष्टवती। पाचकः पचति, सूदः पचति, अग्नौ पचति, चुल्यां पचति, किमपि वक्तुं शक्नुमः। तर्हि कारकाणि विवक्षानुगुणमेव भवन्ति। यदि लेखकस्य कवेः किमपि कापि विवक्षा नास्ति एव अधिकरणविषये स वक्तुमेव नेच्छति बालः उपविशति इत्येव वक्तुम् इच्छति तर्हि कटः इति अधिकरणसंज्ञां न प्राप्नोति। तर्हि भवतः उदाहरणं किम् आसीत्? बालकः पत्रं लिखति। तर्हि बालकः कारयाने पत्रं लिखति, कार्यालये पत्रं लिखति, किमपि वक्तुं शक्नोमि खलु। सत्यं। यदि मम विवक्षा अस्ति चेत् वदामि चेत् तस्मिन् अवसरे विवक्षानुगुणं कस्य पदस्य का कारकसंज्ञा इति प्रश्नः। तत्र क्रियायाः आधारस्य आवश्यकता नास्ति खलु। आवश्यकता नास्ति, आवश्यकता सत्यं। विवक्षानुगुणं आवश्यकता तु अत्रापि नास्ति। केवलं बालः उपविशति इति वदामि चेत् तत्र न कोऽपि दोषः। सत्यं। मम विवक्षानुगुणं यद्यपि अत्र आवश्यकता नास्ति, विवक्षानुगुणम् अहं वदामि चेदेव कटः अधिकरणसंज्ञां प्राप्नोति। यदि कटः अस्ति वाक्ये चेत् तत्र एतादृशं सर्वं चिन्तनम् आवश्यकं भवति। उपविशनक्रिया भवति, तत्र सा क्रिया कुत्र? बाले। बालेन या क्रिया कृता उपवेशननिमित्तं तस्य आधारः कः? तर्हि कटः। स्पष्टम् एतावत्? साक्षात् क्रियायाः आधारः बालः, बालद्वारा क्रियायाः आधारः कटः इति एकम्। द्वितीय उदाहरणे कः भेदः इत्युक्ते अत्र सूदः किं करोति? ओदनं स्थाल्यां पचति। स्थाल्यामेव सूदः ओदनं पचति इति चिन्तयतु। किञ्चित् स्थालीं स्थापयित्वा एव तत्रैव ओदनस्य पचनम् अभवत् अत्र इति उदाहरणे पच धातोः अर्थः कः? विक्लित्तिरूपं फलं तदनुकूलव्यापारः। विक्लित्तिरूपफलं कुत्र? ओदने। अतः साक्षात् फलस्य आधारः ओदनमेव। ओदनद्वारा फलस्य आधारः स्थाली। तर्हि अत्र आधारः कस्य अस्मिन् उदाहरणे स्थाली इति? ओदनद्वारा फलस्य आधारः स्थाली। अत्र पचनक्रिया कुत्र भवति? स्थाल्यां न फलम् ओदने भवति। ओदने तर्हि विक्लित्तिरूपम् ओदने भवति। आम्, फलं। व्यापारः पचनं। व्यापारः कुत्र भवति? व्यापाराश्रयः कः? व्यापाराश्रय ओदनमेव। न न न न पचनक्रियायाः व्यापारः कः? बहु किञ्चित् कर्तव्यं खलु। तत्र जलम् आनीतव्यं, स्थाल्यां स्थापितव्यं। सा सर्वा क्रिया स्वयमेव न भवति। ओदनेन सा क्रिया न कृता, न तु स्थाल्या। सा सर्वा क्रिया केन कृता? सूदेन। तर्हि पचनक्रियाया व्यापारः सूदः। सूदः किं चिन्तयति? मया या क्रिया क्रियते अत्र तस्याः क्रियायाः फलं कुत्र भवतु? ओदने भवतु इति। तस्मात् कारणात् ओदनफल
ओदने फलमस्ति। व्यापारस्य अर्थस्य अत्र धातोः अर्थद्वयं, व्यापारः सूदे फलम् ओदने, किन्तु अत्र किं भवति उपविशति इत्यत्र व्यापारः फलः द्वे अपि बाले एव भवति। तस्मात् कारणात् विश् धातुः अकर्मकधातुः, विश् धातुः अकर्मकः अस्ति। किमर्थं? व्यापारः फलं द्वे अपि एकस्मिन्नेव स्थाने स्तः, तस्मात् कारणात् विश् धातुः अकर्मकः। किन्तु पच धातोः व्यापारः एकस्मिन् स्थाने, फलम् अपरस्मिन् स्थाने, तस्मात् कारणात् पच धातुः सकर्मकः। सकर्मक धातुः यत्र अस्ति तत्र किं किं भवितुमर्हति? फलं यत्र भवति तस्यापि किमपि आधारः भवितुमर्हति। यदि अन्यम् उदाहरणम् अहं वदामि, सूदः ओदनं कोष्ठके पचति, पाकशालायां पचति। अस्तु, सूदः ओदनं पाकशालायां पचति इति उदाहरणे सति, उदाहरणमस्ति चेत् तत्र पाकशालायाम् इति अधिकरणं खलु आधारः। सः आधारः कस्य अस्ति? फलस्य अस्ति वा क्रियायाः अस्ति? क्रियायाः। सत्यं। यथा बालः कटे उपविशति, तत्र क्रिया सर्वा क्रिया बाले भवति। बालेन या क्रिया कृता तस्याः क्रियायाः आधारः कटः। तथैव अत्र यदि अहम् उदाहरणस्य परिवर्तनं करोमि, सूदः ओदनं पाकशालायां पचति, अत्र किं वदामि अहं? पचन क्रियायाः आश्रयः सूदः, सूदेन साक्षात् या क्रिया कृता तस्याः क्रियायाः आधारः पाकशाला, तस्मात् कारणात् पाकशाला अधिकरणम्। अस्मिन् उदाहरणे ओदनं क्रियायाः फलं प्राप्नोति, तस्याः फलस्य आधारः स्थाली, तस्मात् कारणात् अपि स्थाली अधिकरणम्। तर्हि अधिकरणं संज्ञा तस्याः कारणद्वयं भवितुमर्हति। क्रियायाः आश्रयः फलस्य आश्रयः अपि। अस्मिन् उदाहरणे फलस्य आश्रयः। क्रियायाः आश्रयः वा कर्तुः आश्रयः वा? कर्त्रा या क्रिया कृता, कर्त्रा या क्रिया कृता तस्याः न कर्तुः आधारः। बालान् उद्दिश्य वक्तुं शक्नुमः कर्तुः आधारः। कर्त्रा या क्रिया कृता तस्याः क्रियायाः आधारः अपि अधिकरणकारकसंज्ञां प्राप्नोति। नो चेत् क्रियायाः फलं यद् भवति तस्य फलस्यपि आधारः यदस्ति तदपि अधिकरणसंज्ञा प्राप्नोति। तस्मात् कारणात् उदाहरणद्वयं। महोदय, उदाहरण एषः अस्ति चेत् सूदः ओदनं स्थाल्यां पाकशालायां पचति। आम्, सत्यं। तर्हि तत्र अधिकरणद्वयं भवितुमर्हति। एक कर्तृ आश्रयः, कर्तृक्रिया आश्रयः, एक फल आश्रयः। सत्यं। तत्र कोऽपि दोषः अस्ति वा? पाकशालायां सूदः ओदनं स्थाल्यां पचति इति वदामः चेत् अधिकरणद्वयम् अत्र भवितुमर्हति एव द्रक्ष्यते। परन्तु तत्र आधारः भिन्नः भवति। एकः आधारः क्रियायाः, कर्तुः क्रियायाः आधारः भवति, एकः कर्मणः फलस्य आधारः भवति। उत्तमं, बहु उत्तमम् उक्तं भवता। आम्, तावदेव। तत्र दोषः नास्ति इति मन्ये। एकस्य पदस्य एककारकं संज्ञा इति मुख्यविषयः। एकस्मिन् एव वाक्ये समानकारकसंज्ञा बहूनां पदानां भवति वा न वा इति प्रश्नः भवति चेत् भवितुमर्हति इति दर्श्यते। यथा उदाहरणार्थम् अत्र रमेशः सुरेशः च कटे उपविशतः, तत्र रमेशः सुरेशः द्वाभ्यामपि कर्तृसंज्ञा भवति, द्वयोः अपि, क्षम्यताम्।
भवितुमर्हति। तर्हि पाकशालायां सूदः ओदनं स्थाल्यां पचति इति वाक्ये अस्मिन् वाक्ये दोषः अस्ति वा? भवन्तः किं चिन्तयति? कथं स्थाल्यां पचनक्रिया कर्तुं शक्नोति? कीदृशः सूदः सः? स्थाल्यां वा पात्रे इति चिन्तयतु महोदय, सः ओ, मुख्यविषयः स्थाल् नास्ति। इत्युक्ते प्लेट् इति नास्ति वा? नास्ति नास्ति, पात्रे किञ्चित् पात्रे इति चिन्तयतु। ओ, स्पष्टम्? अत्र उपवेशनक्रिया नास्ति, साक्षात् पचनक्रिया एव। अस्तु महोदय अन्यः उदाहरणः अधिकरणं विभक्ति वयं कविषु अन्यतमः कालिदासः, भाषासु अन्यतमः संस्कृतं। आम्। तत्र भवान् किञ्चित् विवरणं कर्तुं शक्नोति वा? अधिकरणक्रिया नास्ति तत्र, अधिकरण नास्ति तत्र, कारकसंज्ञा नास्ति। कारकसंज्ञा नास्ति वा? नास्ति तत्र, तत्र कारकसंज्ञया सप्तमी विभक्ति नास्ति। अवगन्तुं न शक्नोमि, परन्तु कविषु वा भाषासु तत् सप्तमी विभक्ति बहुवचनमेव किल? तथैव उक्तवान् अहं पूर्वमपि, या कापि विभक्ति भवतु, विभक्तिः कारककारणेन भवितुम् अर्हति, नो चेत् अन्यानि अपि कारणानि सन्ति। उपपदविभक्ति। यथा रामेण सह सीता वनं गच्छति, तत्र रामेण इति करणं नास्ति, सः इति पदम् आगच्छति चेत् तस्मात् पूर्वस्य पदस्य तृतीया विभक्तिः इति। उपपद। आम् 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 आम्। उपपदविभक्ति। भवती यदुदाहरणम् उक्तवती एतदपि वा गृहतः तत् पञ्चमी कारक नास्ति वा? गृहतः न, तत्र कारकमेव। गृहतः बालकः विद्यालयं गच्छति, पूर्वं गृहस्य बालकस्य च संयोगः आसीत्। गमनक्रियया गृहस्य बालकस्य च विभागः जातः। अस्मिन् प्रसङ्गे अवधिभूतः गृहं, तस्मात् कारणात् गृहम् इति अपादान संज्ञा गृहस्य, तस्मात् कारणात् तस्य पञ्चमी विभक्ति भवितुम् अर्हति गृहात्। तस्य च पर्यायरूपम् अस्ति गृहतः। अस्तु महोदय। सप्तमी अत्र अधिकरणं नास्ति, अत्र कारण अन्यम् अस्ति, अन्यानि कारणानि सन्ति एव। अत्र अग्रे आगच्छति प्रत्येकस्य विभक्तेः विषये, प्रत्येकायाः विभक्त्याः विषये एकैकः अध्यायः अस्ति अस्मिन्नेव ग्रन्थे। तत्र उपपदविभक्तयः अपि विस्तारेण दत्तानि सन्ति। द्रक्ष्यामः। सरेम अग्रे। तर्हि निष्ठक्रियाया इत्युक्ते भवत्याः प्रश्नः आसीत्। तन्निष्ठक्रियायाः इत्युक्ते अर्थः तु प्रायः स्पष्टः जातः इति मन्ये। इतोपि प्रश्नः अस्ति वा भवत्याः? निष्ठ इत्युक्ते किम् इति, अथवा उदाहरणेन अर्थः स्पष्टः जातः? अहम् ओवराल् अर्थं जानामि, किन्तु निष्ठ एव इति तस्य विवरणं न कर्तुं शक्नोमि। अस्तु अस्तु। निष्ठ इत्युक्ते तस्य सम्बन्धः दृढः अस्ति, दृढसम्बन्धः यत्र अस्ति। कर्तरी या क्रिया अस्ति तस्याः क्रियायाः आधारः एतावदेव। क्रिया कुत्र भवति? कर्तरी भवति क्रिया। तन्निष्ठक्रिया इत्युक्ते क्रियायाः आधारः कर्ता। अहं पूर्वमपि श्रुतवती सत्यनिष्ठः तादृशपदम्। आमाम्। तर्हि तत्र सम्बन्धः दृढः अस्ति, तावदेव।
तर्हि अर्थस्य बोधः जातः वा न वा आम् तत्र? अस्तु, तर्हि अग्रे सरेम। तर्हि अत्र सर्वेषां सूत्राणां सङ्ग्रहः अत्र दृश्यते अस्माकं कृते, तेन लाभः। कानि सूत्राणि तानि? तर्हि अष्टाध्याय्यां कारकसंज्ञाविधायकसूत्राणां क्रमः इत्थम्। अत्र क्रमस्यापि माहात्म्यमस्ति खलु। वयं अस्माभिः दृष्टं पूर्वं स्वतन्त्रः कर्ता अनन्तरम् आगच्छति। तस्मात् कारणात् कुत्रचित् अपादानसंज्ञा कर्तृसंज्ञा एकस्य एव कारकस्य एकस्य एव भवति चेत् तत्र यः अनन्तरम् आगच्छति तस्य प्रधानता प्राधान्यम् इति अस्माभिः दृष्टं। तर्हि ध्रुवमपायेपादानम् अनेन सूत्रेण अपादानसंज्ञा कर्मणा यमभिप्रैति स सम्प्रदानम् एतेन सम्प्रदानसंज्ञा साधकतमं करणं करणसंज्ञा करणकारकम् आधारो अधिकरणम् आधारोधिकरणम् आधारः अधिकरणम् अधिकरणकारकसंज्ञा कर्तुरीप्सिततमं कर्म अनेन कर्मकारकसंज्ञा स्वतन्त्रः कर्ता कर्तृकारकसंज्ञा षट् कारकाणि तेषाम् एतानि मुख्यसूत्राणि। विप्रतिषेधे परं कार्यम् इति परिभाषासूत्रं, तस्यापि अत्रैव प्रसक्तिः, तस्यापि अत्रैव विनियोगः अस्माभिः दृष्टः। अस्तु, एतत् स्पष्टं साधारणतया? तर्हि अग्रे सरेम। अग्रिमः अत्र एकः सूक्ष्मविषयः अस्ति, तर्हि अत्र पठामः एकवारम्। एतेन यदि बोधः भवति, प्रायबोधः भवति वा किमर्थं तथा अस्माभिः चिन्तनीयम्। अस्तु, पठेम अग्रे। JK महोदय पठतु। आम् महोदय। अनभिहिते सूदः तण्डुलं पचति, सूदेन तण्डुलः पच्यते। सर्वे ध्यानेन शृण्वन्तु, अत्र कश्चन सूक्ष्मः विषयः। सूदः तण्डुलं पचति इत्यत्र सूदः कर्ता, कर्तुः सूदस्य ईप्सिततमः तण्डुलः। अत्र तण्डुलः कर्म, तण्डुलः कर्मकारकमिति निश्चये जाते कर्मणि द्वितीया इति सूत्रेण द्वितीय विभक्तिः तण्डुलशब्दात् परा विधीयते। तदा सूदः तण्डुलं पचति इति प्रयोगः सम्भवति। सूदेन तण्डुलः पच्यते इत्यत्रापि सूदः कर्ता तण्डुलः कर्म, किन्तु तण्डुलशब्दात् परा द्वितीय विभक्तिः कुतो न प्रवृत्ता इति आशंका समुदेति। अस्याः शंकायाः समाधानं विस्तरेण निरूप्यते तथा हि। तर्हि अत्र प्रश्नः कः? अत्र अस्मिन् परिच्छेदे कश्चन प्रश्नः दत्तमस्ति, कश्चन प्रश्नः अस्ति अत्र। कः प्रश्नः इत्युक्ते, अस्माभिः पूर्वमपि दृष्टमस्ति, किन्तु आरम्भिकस्तरे तु आम् एतावदेव अस्ति इति अस्माभिः अङ्गीकृतमस्ति, तस्मात् कारणात् न कोऽपि प्रश्नः जातः। सूदः तण्डुलं पचति, सूदेन तण्डुलः पच्यते, कर्तरि प्रयोगः कर्मणि प्रयोगः। अर्थभेदः अस्ति वा एतयोः वाक्योः? नास्ति। सत्यम्, अर्थभेदः तु नास्ति। अत्र द्वयोः वाक्योः अर्थः एकमेव अस्ति। पचनक्रिया भवति, सूदः पचनक्रिया करोति, तण्डुलस्य पचनं भवति इति अर्थः। तर्हि किमर्थम् अत्र सूदः प्रथमाविभक्तौ प्रथमे वाक्ये, तथैव तस्यैव सूदस्य द्वितीये वाक्ये सूदेन इति तृतीयाविभक्त्यन्तं रूपम्, तथैव तण्डुलं तण्डुलः इति एतादृशं रूपपरिवर्तनं किमर्थं, यद्यपि अर्थः समानमेव इति प्रश्नः प्रष्टुं शक्नुमः। प्रश्नस्य स्पष्टता? आम्। तर्हि अग्रे पठतु महोदय। सूदः तण्डुलं पचति इत्यत्र अम् इति द्वितीय विभक्तिः श्रूयते। अम् इत्यस्य अर्थः कर्म इति। अम् कुत्र अस्ति अत्र? तण्डुलं। तण्डुलं। उत्तमं, पठतु अग्रे।
पचति इति तिङन्तम् अपि वाक्ये विद्यते। तत्र ति प्रत्ययः श्रूयते। तस्य ति प्रत्ययस्य अर्थः कर्ता इति। सः कर्ता कः इत्याकाङ्क्षायां वाक्ये श्रूयमाणः सूदः इति वक्तव्यम्। इदमेव इत्थं विलिख्य प्रदर्शयितुं शक्यम्। सूदः तण्डुलं पचति इति। पठतु पूर्णं। सूदः तण्डुलं पचति इति। तण्डुलकर्मकः सूदकर्तृकः पाकव्यापारः इति। सूदः तण्डुलं पचति इति वाक्यस्य अर्थः सम्पन्नः। तर्हि अत्र किं किम् उक्तमस्ति? ति इति प्रत्ययः श्रूयते वाक्ये। अस्मिन् वाक्ये सूदः तण्डुलं पचति इत्यत्र पचति इति तिङन्तं रूपं, तस्य तिङन्तं पदमस्ति। तस्मिन् पदे ति इति प्रत्ययः श्रूयते। तस्य ति प्रत्ययस्य अर्थः किं भवति? कश्चन कर्ता अस्ति। पचति इत्येव यदि वयं शृण्मः तर्हि अस्माकं मनसि कः विचारः, किं ज्ञानं जायते? अत्र कश्चन कर्ता अस्ति, कोऽपि कर्ता अस्ति। सत्यं। सः कर्ता कः इति आकाङ्क्षायां वाक्ये श्रूयमाणः सूदः इति वक्तव्यम्। अस्मिन् वाक्ये सूदः इति अस्माभिः श्रुतं चेत् सः श्रूयमाणः सूदः शब्दः कर्ता इति वक्तव्यम्। इदमेव इत्थं विलिख्य प्रदर्शयितुं शक्यम्। इत्युक्ते अत्र पचति इति दत्तमस्ति, तत्र पचति इत्यस्य अधोभागे कर्ता इति लिखितमस्ति। किमर्थं? ति प्रत्ययः एव कर्ता सूचयति। ति प्रत्ययः एव कर्ता सूचयति। अस्मिन् वाक्ये कः कर्ता इत्युक्ते सूदः इति वक्तुं शक्नुमः। पचनक्रियायाः फलं तण्डुले भवति, तस्मात् कारणात् तण्डुलं कर्मकारकं। कर्मकारकम् इत्यस्मात् कारणात् तस्य द्वितीयविभक्ति इति अग्रे आगच्छति। किन्तु एतावत् यत् लिखितमस्ति तत् स्पष्टमेव इति मन्ये। आम्। अस्तु, अग्रे पठतु। सूदेन तण्डुलः पच्यते इत्यत्र इन् टा इति तृतीयविभक्तिः श्रूयते। जानन्ति वा टा इति? अस्माभिः सुप्रत्ययानां विस्तारेण अध्ययनं न कृतं पूर्वं, किन्तु तत्र टा इति प्रत्ययः अस्ति सुप्रत्ययेषु। सुऔजस्, आम्, सुऔजस्। तत्र टा भ्यां भिस् इति तृतीय पङ्क्तिः अस्ति। तत्र टा इत्यत्र उदाहरणार्थं गुरुः अस्ति चेत् तत्र प्रातिपदिकं किं? गुरु। नो चेत् अन्यत् उदाहरणं भवत् अस्ति चेत्, नो चेत् भवत् अस्ति, अस्तु, भवत् अस्ति चेत् तस्य तृतीयविभक्तिरूपं किं? भवता। भवता। सरित् अस्ति चेत् सरिता। तावदेव खलु। तर्हि तत्र आ इति प्रत्ययः, तत्र सः आ प्रत्ययः कुत्र आगतः इत्युक्ते टा इति अनुबन्धपूर्वक प्रत्ययः। तत्र टकारस्य यत् संज्ञा भवति चुटु इत्यनेन। सत्यं, चुटु इत्यनेन टकारस्य यत् संज्ञा भूत्वा केवलम् आकारः अवशिष्यते। सः आकारः प्रातिपदिकस्य परं स्थापयित्वा भवता, सरिता एतावद् रूपाणि सिद्ध्यन्ति। अस्तु, तर्हि अत्र किम् उक्तमस्ति? अग्रे इन इत्यस्य अर्थः कर्ता इति। पच्यते इति तिङन्तं श्रूयते। तत्र ते इत्यस्य अर्थः कर्म इति। तत् कर्म किम् इत्याकाङ्क्षायां वाक्ये श्रूयमाणः तण्डुलः इव। इदम् एव इदम् इत्थं विलिख्य प्रदर्शयितुं शक्यं। सूदेन तण्डुलः पच्यते इति। तर्हि अत्र वदामि एकवारं, तेन अग्रिमस्य परिच्छेदस्य अर्थबोधः सुलभतया भवितुमर्हति। अत्र पश्यन्तु, सूदः तण्डुलं पचति इति वाक्ये पचति इति तिङन्तं रूपं वयं जानीमः। अत्र ति इति प्रत्ययः
ती प्रत्ययेन अस्माकं मनसि ज्ञानं किं जायते? अत्र कश्चन कर्ता अस्ति इति। तर्हि सूदः इति कर्ता इति वयं जानीमः। तर्हि सूदः इत्यस्य कर्तुः ज्ञानं पचति इत्यत्र यः ती प्रत्ययः अस्ति तेन एव जायते। पचति इत्यत्र ती प्रत्ययः एव साक्षात् वदति अत्र कश्चन कर्ता अस्ति। तर्हि सः कर्ता क इति द्रक्ष्यामः चेत् सूदः अस्ति इति वयं जानीमः। तण्डुलस्य विषये किमपि उक्तं नास्ति अत्र पचति इत्यनेन। ती प्रत्ययः केवलं कर्तृबोधं करोति ती प्रत्ययः। तथैव अत्र पच्यते इत्यत्र ते इति प्रत्ययः यदि वयं चिन्तयामः, अत्र धातुः अस्ति चेत् धातोः फलमपि अस्ति, व्यापारः अपि अस्ति इत्यस्य किमपि नास्ति विषयः अत्र। पच धातोः विक्लित्तिरूपफलं, तस्य आश्रयस्य कर्ता सूदः, फलस्य कर्ता तण्डुल इत्यस्य चिन्ता मास्तु इदानीं। केवलम् अत्र सिण्टाक्टिकली पश्यन्तु, कुत्रापि ती इति अस्ति चेत् अस्माकं मनसि कः बोधः जायते? अत्र कर्ता अस्ति इत्येव। स्पष्टम्? ती इति द्रक्ष्यामः चेत्, पश्यामः चेत् अत्र कर्ता अस्ति इति ज्ञानं जायते एव, तत्र न कोऽपि भ्रमः। तथैव पच्यते एतादृशं रूपं यदि वयं द्रक्ष्यामः चेत्, पश्यामः चेत्, ते इति प्रत्ययेन कः अर्थः स्पष्टतया अवगन्तव्यः? अत्र कर्म अस्ति। सत्यं? तर्हि कर्म अस्ति इत्यस्य ज्ञानं पच्यते इत्यत्र यत् ते प्रत्ययः अस्ति तेन एव जायते। तस्य पुनरेकवारं किमपि चिन्तनम् आवश्यकं नास्ति इत्येव विषयः। स्पष्टं? तर्हि कर्ता एतस्मिन् वाक्ये यः कर्ता अस्ति सः कर्ता साक्षात् ती प्रत्ययेन एव स्पष्टीकृतः इत्येव विषयः। कर्मतण्डुलम् इति भिन्नः विषयः। ती प्रत्ययः एव साक्षात् अत्र कर्तृपदमपि बोधयति इति अवगच्छन्तु। तथैव अस्मिन् वाक्ये ते प्रत्ययः साक्षात् अत्र कर्मकारकमपि बोधयति। तस्य पुनरेकवारं किमपि अन्यत् निरूपणम् आवश्यकं नास्ति इति सूक्ष्मविषयः। अग्रे पठेम। तेन पुनः महोदय, तत्र ते इति आत्मनेपदी प्रत्ययः किल, अतः भवितुमर्हति। साधारणतया कर्तुः मुख्यत्वं नास्ति इति कारणेन विना कर्तुः अपि वाक्यं वक्तुं शक्नुमः किल? उत्तमः प्रश्नः। अत्र यः ते प्रत्ययः अस्ति सः यकारात् परमस्ति, तस्यापि बोधः आवश्यकमस्ति। मध्ये यक् प्रत्ययः अस्ति। लभते डयते तादृशं ते प्रत्ययः न। तादृशं ते प्रत्ययः अस्ति चेत् सः प्रत्ययः अपि केवलं कर्तृबोधकं, कर्मबोधकं नास्ति। अत्र यकारः अस्ति मध्ये, यक् प्रत्ययः, कर्मणि यक् इत्यनेन य अस्ति। यद्यपि अत्र उक्तं नास्ति, तर्हि तस्य तात्पर्यः एतावदेव। भवत्याः प्रश्नः समीचीनः। उदाहरणार्थं खगः आकाशे डयते, डयते, तत्रापि अन्तिमः प्रत्ययः कः अस्ति? ते इति। ते प्रत्ययः तत्रापि केवलं कर्तृबोधकं। सत्यं, केवलं कर्तृबोधकं। यत्र मध्ये यकारः अस्ति, यक् प्रत्ययः अस्ति, तस्मात् परं ते अस्ति चेत् यः कर्मबोधकम्, एषः ते प्रत्ययः कर्मबोधकम् अस्ति इति विषयः। महोदय, डयते यते ओन्ली रे? न न न, तत्र डय धातुः, यद्यपि मध्ये य अस्ति, लभते इति चिन्तयतु। लभते, वर्तते, लभते, वर्तते, वन्दते, शोभते, शोभते, तत्र मध्ये यकारः नास्ति खलु, केवलं आत्मनेपदी रूपं, पदे धातुः आत्मनेपदी, तस्मात् कारणात् अन्ते ति इत्यस्य स्थाने ते प्रत्ययः। सत्यं? डयते इत्यत्र यः यकारः अस्ति सः यक् प्रत्ययेन न आगतः, साक्षात् धातोः एव अंशः सः। अस्तु। डी वा डे वा न स्मरामि, डी धातुः तस्य गुणसंज्ञां भूत्वा अनन्तरं तस्य एचयो वायावः सन्धिं भूत्वा यकारः आगच्छति। आम्,
अस्तु पुनः वदतु महोदय यकारः डयते आत्मनेपदी कर्तृबोधक कर्तृबोधकमेव परस्मैपदी धातुः अस्ति चेत् अन्तिमः ति प्रत्ययः आत्मनेपदी धातुः अस्ति चेत् अन्तिमः ते प्रत्ययः उभयपदी धातुः अस्ति चेत् यद् रूपम् उक्तमस्ति तदनुसारं वक्तुं शक्नुमः किन्तु एतद् रूपं कर्तृबोधकम् अस्ति इत्येव कर्तरि प्रयोगः खलु अत्र आम् कर्तृबोधकं तस्मात् कारणात् सूदः इत्यस्य कारकत्वं कर्तृकारकत्वं साक्षात् कर्म क्रियापदेनैव उक्तमस्ति इति विषयः तथैव यत्र पच्यते एतादृशं रूपमस्ति तत्र अन्तिमः ते यकारात् परं यः ते प्रत्ययः सः कर्मकारकं बोधयति तर्हि तत्ते इति न वक्तव्यं यते इति वक्तव्यं सत्यं सत्यम् आम् अर्थः स्पष्टः वा आम् अस्तु स्मिता महोदय पठतु अग्रे अग्रिमपुटं वा महोदय आम् अत्र आरभ्य तण्डुलकर्मकः तण्डुलकर्मकः सूदकर्तृकः पाकव्यापारः इत्येव अर्थः सूदेन तण्डुलः पच्यते इति वाक्यस्य अपि अत्र इदमपि ज्ञातव्यं वटुः जलम् आनयति इति इदं वाक्यं शुद्धं किन्तु इमम् एव अर्थं बोधयितुं वटुः जलम् उदकम् आनयति इति प्रयोगः न सम्भवति कुतः जलार्थबोधकयोः द्वयोः उपादानम् अस्मिन् वाक्ये अस्ति एकम् अर्थं बोधयितुम् एकं पदं पर्याप्तं तमेव अर्थं बोधयितुं न द्वितीयं पर्यायपदम् अपेक्षितम् अर्थबोधनाय खलु शब्दस्य प्रयोगः एकस्मात् शब्दात् अर्थः ज्ञातः चेत् तस्य एव अर्थस्य बोधनाय द्वितीयस्य शब्दस्य न कथमपि अवसरः अतः एव एषः न्यायः प्रवृत्तः उक्तार्थानाम् अप्रयोगः इति एकेन शब्देन अर्थः उक्तः चेत् तस्य एव अर्थस्य बोधनाय न द्वितीयस्य शब्दस्य प्रयोगः इति अस्य न्यायस्य अर्थः प्रकृते तु सूदः तण्डुलं पचति इत्यत्र यथा कर्मणः परो द्वितीया श्रूयते तथैव सूदेन तण्डुलः पच्यते इत्यत्रापि कर्मभूतात् तण्डुलात् परा द्वितीया कुतः न इति शङ्का समुत्थापिता यदि शङ्कानुगुणं सूदेन तण्डुलः पच्यते इत्यत्र तण्डुलात् अपि द्वितीया स्यात् तदा सूदेन तण्डुलं पच्यते इति स्यात् तदा कर्मरूपार्थं बोधयितुं सूदेन तण्डुलं पच्यते अम् इति ते इति शब्दद्वयं प्रयुक्तं भवति आम् अत्र स्थगयामः तर्हि अत्र स्पष्टः भवति वार्ता तर्हि आम् अत्रैव आम् आम् पश्यन्तु सूदेन तण्डुलं पच्यते इत्यत्र पच्यते इत्यत्र यः ते प्रत्ययः सः एव साक्षात् कर्मबोधकमस्ति तस्मात् उपरि पुनः एकवारं तण्डुलम् इति अं प्रत्ययं स्थापयित्वा तण्डुलस्य कर्मकारकसंज्ञकत्वं किमर्थम् आवश्यकं नास्ति आवश्यकम् इति आशयः उक्तार्थानाम् अप्रयोगः इत्युक्ते एकवारम् अर्थम् उक्तमस्ति एकेन शब्देन चेत् तर्हि द्वितीयस्य शब्दस्य समानार्थबोधकत्वम् आवश्यकं नास्ति उदाहरणं किमस्ति अत्र जलस्य किमपि अस्ति खलु अत्र उदाहरणं वटुः जलम् उदकम् आनयति कुत्र गतः सः तृतीये आमाम् अत्र पश्यतु वटुः जलम् उदकम् आनयति जलमित्येव उदकम् उदकम् इत्येव जलं वटुः जलम् आनयति इत्येव पर्याप्तं नो चेत् वटुः उदकम् आनयति इत्येव पर्याप्तम् एकस्मिन् वाक्ये एव वटुः जलम् उदकम् आनयति इति कोऽपि न वदति तत्र दोषः स्पष्टं तर्हि एकस्य एव अर्थस्य बोध एकेन शब्देन अर्थबोधः जायते चेत् द्वितीयस्य शब्दस्य आवश्यकता नास्ति इति सामान्य अर्थः तदेव अत्रापि ते इति प्रत्ययः कर्म सूचयति तदनन्तरं तस्मात् उपरि अम् इति प्रत्ययस्य आवश्यकता नास्ति स्पष्टं वा
महोदय विशेषण पूर्वपदम् अस्ति चेत् तत्रापि उक्तानार्थम् उक्तार्थानाम् अप्रयोगः इति न भवति किल? तथा न भवति। कीदृशः धवलः, शङ्खमिव धवलः, तादृशं बहूनि विशेषणपूर्वपदानि उक्त्वा वदामः किल? न, कीदृश तत्र कृष्णः तादृशं विशेष अर्थः अस्ति खलु। विशेषणस्य कार्यमेव तावत् अर्थबोधं करोति सः। यदुक्तमस्ति तस्यैव अर्थस्य पुनरुक्तिः नास्ति। तस्मादुपरि किम् उक्तार्थानाम् अप्रयोगः इति अस्ति। विशेषणमपि कीदृशः कृष्णवर्णः, कीदृशः श्वेतवर्णः, तदर्थं बोधयितुमेव बहूनि पदानि तत्र उपयुज्यामहे किल? सत्यं, किन्तु किमपि अन्यत् नूतनः विषयः अस्ति तत्र, नूतन अर्थः अस्ति, समान अर्थः नास्ति, केवलं समान अर्थः नास्ति, विशेष अर्थः अस्ति। यथा अत्र जलम् उदकम्, अत्र किमपि नूतनत्वं नास्ति। शीतलं जलम् अस्ति इति चिन्तयतु। वटुः शीतलम् उदकम् आनयति, तत्र शीतलम् इति किं करोति? उदकस्य विशेषणरूपेण किमपि अन्यं गुणं वर्णयति उदकस्य। एकमेव विशेषणम् अस्ति चेत् तत्र सन्देहः नास्ति। बहूनि विषयानि एकम् अर्थमेव बोधयितुम् उपयुज्यामः चेत् तत्रापि दोषः भवितुम् अर्हति। अस्तु। यदि अत्र बहुमूल्यं शीतलम् उदकं बिस्लेरी आनयामि इति वदामि चेत् न दोषः। बहुमूल्यं किमपि वदति, शीतलं किमपि अन्यत् अस्ति, उदकं किमपि अन्यत् अस्ति, समानार्थकं नास्ति खलु। जलम् उदकं तावदेव विषयः। आङ्ग्लभाषया तु तादृश दोषः क्रियते एव। पात्वे अस्ति वा तथा? आम्। कथम्? आङ्ग्लभाषया एतादृश दोषः क्रियते किल? कथम्? पात्वे तादृशं जनाः वदन्ति। पात्वे इत्युक्ते पात् अपि वे एव किल? वे अपि पात् एव किल? आमां, किन्तु एकस्मिन् एकवाक्ये द्वयानामपि उपयोगं न भवति खलु। कानिचन वाक्येषु तादृशः दोषः क्रियते। कथं? शो मी पात् नो चेत् शो मी द वे, शो मी द वे पात् न वदामः खलु। प्रायः सर्वासु भाषासु समाना एव स्थितिः। एकस्मिन् अर्थे एकस्य एव शब्दस्य प्रयोगः, अन्यः शब्दः अस्ति चेत् किञ्चित् विशेष अर्थं पूरयति सर्वत्र एव सर्वदा। अस्तु, तर्हि अस्माकं विषयः स्पष्टः वा? अत्र ते इति कर्म बोधयति, अम् इत्यस्य पुनरेकवारम् आवश्यकता नास्ति। तथैव अग्रिमस्य अपि। स्मिता महोदय पठतु अग्रे। एवञ्च वटुः जलम् उदकम् आनयति इति प्रयोगः यथा न युक्तः तथैव सूदेन तण्डुलं पच्यते इति प्रयोगः अपि न युक्तः भवति। अतः येन केनापि कर्म अनुक्तम् अनभिहितं चेत् द्वितीया विभक्तिः कर्मणः परा भवति। कर्म येन केनापि उक्तं चेत् न प्रवर्तते एव। एवं तर्हि केन उक्तं भवति इति चेत् तिङ् प्रत्ययेन कृत् प्रत्ययेन तद्धितेन समासेन च इति गृह्यताम्। तिङ् प्रत्ययेन कर्मणः अभिधाने सति द्वितीया न भवति इत्यस्य उदाहरणं सूदेन तण्डुलः पच्यते इति दर्शितम्। कृत् प्रत्ययेन कर्मणः अभिधाने तु द्वितीया न भवति इत्यस्य बालेन श्लोकः पठितः इति उदाहरणं ज्ञेयम्। अत्र प्रत्ययार्थः कर्म इति। सूदेन तण्डुलः पच्यते इत्यत्र तण्डुलात् द्वितीया कुतः न इति यथा शङ्का जागर्ति, तथैव सूदः तण्डुलं पचति इत्यत्र कर्तृवाचकात् सूदशब्दात् तृतीया कुतः न इति सन्देहः समुदेति। कर्तृकरणयोः तृतीया इति सूत्रेण हि कर्तरि तृतीया विधानात्। अत्रापि शङ्कानुगुणं सूदेन तण्डुलं पचति इति प्रयोगः क्रियते तदा कर्तारं बोधयितुम् एव इन इति ति इति शब्दद्वयं प्रयुक्तं भवति। तदा
वटुः जलम् उदकम् आनयति इति वाक्यसदृशम् एव स्यात्। अतः येन केनापि अनुक्तः चेदेव कर्तृवाचकात् तृतीया भवति। कर्ता उक्तः चेत् तृतीया न भवति इति ज्ञेयम्। तिङ् प्रत्ययेन कर्तुः अभिधाने तृतीया न भवति इत्यत्र सूदः तण्डुलं पचति इति उदाहरणं दर्शितम्। कृत् प्रत्ययेन कर्तुः अभिधाने तृतीया न भवति इत्यत्र उदाहरणं तु बालः श्लोकं पठितवान् इति। अत्र तवतु प्रत्ययस्य अर्थः कर्ता इति। एषः अभिप्रायः भगवता पाणिनिना अनभिहिते इति एकपदात्मकेन सूत्रेण आविष्कृतः। उत्तमं। तर्हि अनभिहिते इति अधिकारसूत्रमस्ति अष्टाध्याय्याम्। अनभिहिते तर्हि अस्य किञ्चित् वदामि अत्र, शृण्वन्तु। अनभिहिते इत्युक्ते किम्? अनुक्ते। यदि सामान्यतया अर्थबोधनं कुर्मः चेत् अनुक्ते। अनुक्ते इत्युक्ते किम्? उक्तं नास्ति। उक्तं नास्ति चेत् तस्य कः वा अर्थः? यथा वयं दृष्टा अस्ति अत्र, सूदेन तण्डुलः पच्यते इत्यत्र ते इति प्रत्ययेन तण्डुलस्य कर्मत्वम् उक्तमस्ति। स्पष्टम्? ते इति प्रत्ययेन तण्डुलस्य कर्मत्वम् उक्तमस्ति। तस्मात् कारणात् अस्य किमपि अन्यत् परिवर्तनं न कर्तव्यम्, आवश्यकता एव नास्ति। किन्तु सूदस्य विषये ते प्रत्ययेन किमपि उक्तं नास्ति। अत्र ते इति यकारात् परं यः ते प्रत्ययः, सः कर्तृविषये किमपि न वदति खलु। तर्हि सूदः अनुक्ते सति तस्य किञ्चित् कर्तव्यम् अस्माभिः। तस्मात् कारणात् अत्र इन् प्रत्ययः आगत्य सूदेन इति भवति। स्पष्टम्? नो चेत् एतद् उदाहरणमपि पश्यन्तु। सूदः तण्डुलं पचति। ध्यानेन शृण्वन्तु। पचते इति क्रियापदम्। अत्र ति प्रत्ययः साक्षात् अत्र एतस्मिन् वाक्ये कश्चन कर्ता अस्ति इति बोधयति। तर्हि सूदस्य कर्तृत्वं पचति इत्यत्र यः ति प्रत्ययः तेन एव उक्तम् अस्ति। तण्डुलस्य विषये किमपि उक्तं नास्ति। तस्मात् कारणात् तण्डुलस्य कर्मकारकसंज्ञाम् अस्ति। कर्मकारकत्वेन तत्र अम् प्रत्ययः स्थापितव्यः इति सर्वं ज्ञात्वा तण्डुलम् इति रूपं भवति। तर्हि साधारणतया किं वदामः? तिङ् प्रत्ययं द्रक्ष्यामः, तिङन्तं रूपं दृष्ट्वा तत्र यः प्रत्ययः अस्ति तेन यत्किमपि उक्तमस्ति तस्य विषये चिन्ता मास्तु। तेन प्रत्ययेन यत् उक्तं नास्ति तस्य विषये अस्माभिः चिन्तनं कर्तव्यम्। एतदेव विषयः। यदि एतत् स्पष्टं वा? तर्हि अत्र उदाहरणद्वयं ति ते इति। अनन्तरं कुत्र एतादृशी स्थितिः अस्ति इति प्रश्नः भवितुम् अर्हति। तर्हि अनन्तरम् एतद् उदाहरणमस्ति। बालेन श्लोकः पठितः। पठितः इति क्त प्रत्ययान्तरूपम् अस्माभिः पूर्वमेव पठितम्। क्त प्रत्ययान्तरूपं पठितः। पठितः क्त प्रत्ययान्तरूपं किं सूचयति? कर्मणि भूतकाले एतस्य प्रयोगः वयं जानीमः। आम्, किन्तु यत्र कुत्रापि कर्तरि अपि बोधयति। सत्यं, कर्तरि प्रयोगे अपि भवति। आम् आम्, तत् विशेषः भवितुम् अर्हति। सामान्यतया तप्रत्ययः कर्मणि भूतकालं सूचयति इत्यस्य विषये कश्चन सन्देहः कस्यापि मनसि? अन्येषाम् सर्वं स्पष्टं वा? अन्येषां कृते अपि तप्रत्ययः एतत् स्पष्टं चेत् श्लोकः इति कर्मकारकत्वम् अस्ति अत्र। तस्य किमपि अन्यत् चिन्तनम् आवश्यकं नास्ति। बालः इत्यस्य बालेन इति कर्तव्यं। किमर्थं? त इति बालस्य विषये किमपि न वदति। त इति केवलं कर्मत्वं बोधयति।
कर्तृविषये तस्य तेन किमपि न उक्तमस्ति। कर्तृविषये अनुक्ते सति बालस्य बालेन भवति। तर्हि कुत्र कुत्र एतादृशी स्थितिः इत्युक्ते तिङ् प्रत्ययेन कृत् प्रत्ययेन तद्धितेन समासेन च तद्धितानां समासानां विषये अत्र उदाहरणानि न दत्तानि सन्ति। तिङ् प्रत्ययस्य विषये उदाहरणद्वयं सूदेन तण्डुलः पच्यते सूदः तण्डुलं पचति इति उदाहरणद्वयं। क्त्व प्रत्ययस्य विषये एकम् उदाहरणम् एतमस्ति बालेन श्लोकः पठितः। तथैव अन्यत् उदाहरणमस्ति अत्र बालः श्लोकं पठितवान्। क्तवतु प्रत्ययः किं बोधयति? पठितवान् इति प्रत्ययः किं बोधयति? कर्तृ बोधयति वा कर्म बोधयति? कर्तृ बोधयति, भूतकालमपि बोधयति। अस्तु, कालस्य तु चिन्ता मास्तु, कर्तृ बोधयति खलु, कर्ता बोधयति। तस्मात् कारणात् बालस्य किमपि मा करोतु, श्लोकं न बोधयति। तस्मात् कारणात् एव तस्य कर्मकारकत्वं कर्मकारककारणात् तस्य च अं प्रत्यय स्थापयित्वा श्लोकम् इति रूपसिद्धिः इति विषयः। तर्हि अनभिहिते एव कारक विभक्तयः भवति। अनभिहिते इत्युक्ते अनुक्ते इत्येव विषयः। स्पष्टं वा? I know this is a little bit subtle, but I think प्रायः स्पष्ट इति मन्ये। तर्हि एषः उपसंहारः इति अपि अस्ति, तत् भवन्तः एव पठतु, आवश्यकं चेत् अग्रिमायां कक्षायां पुनरेकवारं द्रक्ष्यामः, तेन पुनरावृत्तिः भवितुम् अर्हति। एतत् दृष्ट्वा अग्रे सर्तुं शक्नुमः। सो दिस् कवर्स् मोस्ट ऑफ द मेन न्यू कान्सेप्ट्स्। तदनन्तरं विभक्तिविषये आगच्छति, केन कारिकेन का विभक्तिः, तत्रापि प्रथमा विभक्तिः इति एक लघु एव पाठः। द्वितीया विभक्तिविषये तत्र बहु किञ्चित् अस्ति। कारकद्वितीया एकम् अस्ति, एतत् सर्वं कारकद्वितीया। तदनन्तरम् उपपदविभक्तयः अपि अस्ति तत्र अग्रे। एतद् यदा वयं द्रक्ष्यामः तत्र युबि महोदयस्य प्रश्नस्य अपि समाधानं प्राप्नुमः, किमर्थम् एतस्य आवश्यकम् इति। अस्तु, अत्र स्थगयामः। अस्माकं येन क्रमेण कारकसूत्राणि पूर्वं वयं पठितवन्तः, तादृशक्रमेण नास्ति वा विभक्ति? कर्तृ रीप्सिततम कर्म लास्ट बट वन आसीत्, स्वतन्त्रकर्ता अन्तिमसूत्रम् आसीत्, परा इति एव, तादृशं न भवति वा विभक्ति? भवति, केवलं कर्तृ प्रथमा विभक्ति विषये किञ्चित् विशेषः अस्ति। न तथा न, सत्यं अत्र किञ्चित् भिन्नः क्रमः, भिन्नक्रमेण उक्तं विभक्ति। आमाम्, पाणिनिना किञ्चित् विशेष चिन्तनं कृतं, सत्यम्। अस्तु, स्थगयामः अत्र। तर्हि पुनरेकवारं पठतु, पठित्वा अग्रे इत्यत्र आरभ्य अग्रे सरेम अग्रिमायां कक्षायां। गृहपाठरूपेण किञ्चित् कर्तुम् इच्छन्ति वा भवन्तः? आम्। अस्तु, चिन्तयामि तर्हि। अस्तु, स्थगयामः अत्र। आम्। प्रश्नः नो चेत् अस्तु, विद्यामहोदय अन्तिमं प्रार्थना करोतु। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते, पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्तिः। हरिः ओम श्री गुरुभ्यो नमः। हरिः ओम। सर्वेभ्यः धन्यवादाः। पुनर्मिलामः। धन्यवादः। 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 धन्यवादः।